सर्वेभ्यः नमो नमः। शुभसन्ध्या। मम नाम शिन्द्यामूलः अस्ति। शारदा संस्कृत क्लासेस् इति नाम्ना विशेषवर्गं चालयामि। अस्माकं लातूर्नगरे प्रसिद्धम् अष्टविनायकमन्दिरं वर्तते। तत्र अद्य वटपूर्णिमा अपि वर्तते, तथा च मङ्गलवासरः वर्तते। एतस्मात् कारणात् प्रतिवर्षानुसारम् अस्माकं हस्तात् तत्र अतिसुन्दररीत्या महाआरतीम् अभवत्। मनसा आनन्दं व्यक्तं करोमि। मम पिता, मम माता, मम भ्रातुः भार्या तथा च भ्रातुः पुत्रौ अपि तत्र आसन्। अनन्तरम् अस्माकं वसतिगृहस्य अपि छात्राः तत्र आसन्। अतीव सुन्दररीत्या तत्र महाआरतीं सम्पन्ना जाता। प्रायः 2011 वर्षतः वयं प्रतिवर्षे तत्र महाआरतीं जून मासे स्वीकुर्मः। कारणं किं वर्तते? विद्यालयस्य प्रारम्भात् पूर्वम् अस्माकम् उपरि देवस्य कृपा आवश्यकी वर्तते। एतस्मात् कारणात् मनसा सन्तुष्टः अस्मि। अस्तु, धन्यवादः तर्हि।